नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मताम् तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीं शरणमहं प्रपज्ये सुतरसि तरसे नमः देवीमम्बामजनयन्तदेवस्तां विश्वरूपां पशवो वदन्ती सा नो मन्द्रेषु मूजन् दुहाना धेनुर्वागस्वानुपसुष्ठुतैतु अदितिह्यजनिष्ठदक्षया दुहिता तव तां देव अन्वजायन्तभद्रामृतबन्धवः अनन्तां विजयां शुद्धां शरण्यां शिवदां शुभाम् कारसंयुक्तां वीतिहोत्रसमन्विताम् अर्धेन्दुलसितं देव्या बीजं सर्वार्धसाधकम् एवमेकाक्षरं मन्त्रं कवयः शुद्धचेतसः जायन्ति परमानन्दमयाः ज्ञानाम्बुराशयः वाङ्मया ब्रह्मभूस्तस्मात् अष्टवक्रसमन्वितं सूर्यो वाम श्रोत्रं विन्दुः संयुक्ताष्टातृतीयकः नारायणेन सम्मिश्रो वाद्यश्चाधरयुक्तयः विच्छेन वार्णकोणः स्यात् महानन्दप्रदायकः एतेन सर्वसिद्धिः स्यात् एतन्मे निश्चयं ध्रुवं हृत्कुण्डरीकमध्यस्तां प्रातः पाशाङ्कुशधरां सौम्याम् वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकामधुहां भजे भजामि त्वां महादेवीं महाभयविनाशिनीं महादारिद्र्यशमनी महारूपामहुत्कट अनन्तात्वमलक्षात्वम् एक सर्वत्र वर्तते मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरं नास्ति शैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविनाशिनीं नमामि भवभीतोऽहं संसारानवतारिणीं महादुर्गा नितरामि महादेव्याः प्रसादतः महादेव्याः प्रसादतः नमो महा देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मताम् तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपज्ये सुतरसि तरसे नमः देवीमम्बामजनयन्तदेवस्ताम् विश्वरूपां पशवो वदन्ती सा नो मन्द्रेषु मूर्जन् दुहाना धेनुर्वागस्वानुपशुष्ुतै तु अदितिह्यजनिष्ठदक्षया दुहिता तवा ताम् देव अन्वजायन्तभद्रामृतबन्धवः अनन्तां विजयां शुद्धां शरण्यां शिवदां शुभां वियदाकारसंयुक्तां वीतिहोत्रसमन् विताम् अर्धेन्दुलसितं देव्या बीजं सर्वार्धसाधकम् एवमेकाक्षरं मन्त्रं कवयः शुद्धचेतसः जायन्ति परमानन्दमयाः ज्ञानाम्बुराशयः वाङ्मया ब्रह्मभूस्तस्मात् अष्टवक्रसमन्वितम् सूर्यो वाम विन्दुः संयुक्ताष्टा तृतीयकः नारायणेन सम्मिश्रो वाद्यश्चाधरयुक्तयः विच्चे वा नकोणः स्यात् महानन्दप्रदायकः एतेन सर्वसिद्धिः स्यात् एतन्मे निश्चयं प्रातः पाशाङ्कुशधरां सौम्याम् वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकामधुहां भजे भजामि त्वां महादेवीं महाभयविनाशिनीं महादारिद्र्यशमनी महारूपामहुत्कट अनन्ता त्वमलक्षा त्वम् एक सर्वत्र वर्तते मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरं नास्ति सैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविनाशिनीं नमामि भवभीतोऽहं संसारानवतारिणीं महादुर्गाणि तरामि महादेव्याः प्रसादतः महादेव्याः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मताम् तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपज्ये सुतरसि तरसे नमः देवीमम्बामजनयन्तदेवस्ताम् विश्वरूपां पशवो वदन्ति सा नो मन्द्रेषु मूर्जन् दुहाना धेनुर्वागस्वानुपशुष्टुतै तु दुहिता तव तां देव अन्वजायन्तभद्रामृतबन्धवः अनन्तां विजयां शुद्धां शरण्यां शिवदां शुभां वियदाकारसंयुक्तां वीतिहोत्रसमन्विताम् अर्धेन्दुलसितं देव्या बीजं सर्वार्धसाधकम् एवमेकाक्षरं मन्त्रं कवयः शुद्धचेतसः जायन्ति परमानन्दमयाः ज्ञानाम्बुराशयः वाङ्मया ब्रह्मपूस्तस्मात् अष्टवक्रसमन्वितम् सूर्यो वाम विन्दुहु विन्दुः संयुक्ताष्टा तृतीयकः नारायणेन सम्मिश्रो वाद्यश्चाधरयुक्तयः विच्चेन स्यात् महानन्दप्रदायकः एतेन सर्वसिद्धिः स्यात् एतन्मे निश्चयं ध्रुवम् कृत्कुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकाम् त्रिनेत्रां रक्तवसनां भक्तकामधुहां भजे भजामि त्वां महादेवीं महाभयविनाशिनीं महादारिद्र्यशमनी महारूपा महोत्कट अनन्तात्वमलक्षात्वम् एक सर्वत्र वर्तते मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरं नास्ति सैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविनाशिनीं नमामि भवभीतोऽहं संसारानवतारिणीम् महादुर्गाणि तरामि महादेव्याः प्रसाद महादेव्याः प्रसाद नमो देव्यै महादेव्यै शिवायै सततं नमः नम प्रकृत्यै भद्रायै नियताः प्रणताः स्मताम् तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः देवीमम् वामजनयन्तदेवस्तां विश्वरूपाम् पशवो वदन्ति सा नो मन्द्रेषु मूर्जन् दुहाना धेनुर्वागस्वानुपसुष्टुतै अदितिह्यजनिष्ठदक्षया दुहिता तव तां देव अन्वजायन्तभद्रामृतबन्धवः अनन्तां विजयां शुद्धां शरण्यां शिवदां शुभां वियदाकारसंयुक्तां वीतिहोत्रसमन्विताम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं मन्त्रं कवयः शुद्धचेतसः जायन्ति परमानन्दमयाः ज्ञानाम्बुराशयः वाङ्मया ब्रह्मपूस्तस्मात् अष्टवक्रसमन्वितम् सूर्यो वाम श्रोत्रं विन्दुः संयुक्ताष्टातृतीयकः नारायणेन वाद्यश्चाधरयुक्तयः विच्चे वार्नकोणः स्यात् महानन्दप्रदायकः एतेन सर्वसिद्धिः स्यात् एतन्मे निश्चयं ध्रुवं प्रातः पाशाङ्कुशधरां सौम्याम् वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकामधुहां भजे भजामि त्वां महादेवीं महाभयविनाशिनीं महादारिद्र्यशमनी महारूपामभोत्कट अनन्ता त्वमलक्षा एक सर्वत्र वर्तते मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरं नास्ति सैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविनाशिनीं नमामि भवभीतोऽहं संसारानवतारिणीं महादुर्गाणि तरामि महादेव्याः प्रसादतः महादेव्याः नमो देव्यै महादेव्यै शिवायै सततं नमः नमप्रकृत्यै भद्रायै नियताः प्रणताः स्मताम् मग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपज्ये सुतरसि तरसे नमः देवीमम्बामजनयन्तदेवस्ताम् विश्वरूपां पशवो वदन्ति सा नो मन्द्रेषु मूर्जन् दुहाना धेनुर्वागस्वानुपशुष्टुतै दुहिता तव तां देव अन्वजायन्तभद्रामृतबन्धवः अनन्तां विजयां शुद्धां शरण्यां शिवदां शुभां वियदाकारसंयुक्तां वीतिहोत्रसमन्विताम् अर्धेन्दुलसितं देव्या बीजं सर्वार्धसाधकम् एवमेकाक्षरं मन्त्रं कवयः शुद्धचेतसः जायन्ति परमानन्दमयाः ज्ञानाम्बुराशयः वाङ्मया ब्रह्मभूस्तस्मात् अष्टवक्रसमन्वितम् सूर्यो वाम विन्दुः संयुक्ताष्टा तृतीयकः <laughs> नारायणेन सम्मिश्रो वाद्यश्चाधरयुक्तयः विच्चेन स्यात् महानन्दप्रदायकः एतेन सर्वसिद्धिः स्यात् एतन्मे निश्चयं ध्रुवं हृत्कुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकाम् त्रिनेत्रां रक्तवसनाम् भक्तकामधुहां भजे भजामि त्वां महादेवीं महाभयविनाशिनीं महादारिद्र्यशमनी महारूपामभुत्कट अनन्तात्वमलक्षात्वम् एक सर्वत्र वर्तते मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरं नास्ति सैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविनाशिनीं नमामि भवभीतोऽहं संसारानवतारिणीं महादुर्गाणि तरामि महादेव्याः प्रसादतः महादेव्याः प्रसादतः इति श्रीदुर्गातन्त्रे श्रीदुर्गाहृदयं स्तोत्रं सम्पूर्णम्